पवस्व मघास्वाय शश्वति स्वस्ति। तद्वां दात्रं मही कीर्तेन्यं भोक्तैद्वो वाजे सदविद्धव्यो अर्यः। नरास्तुपते पद्वियाय कक्षीवते अरदसं पुरन्धिम्। कारोचराच्छपादस्वस्य वृष्णः शतं कुम्भासिञ्चतं सुरायाः। हिमेनाग्निं समावारजेषां ऋतुमतीमूर्जमस्मा अधत्तम्। ऋषीशे अद्रिमश्विनावनीतमुन्यन्यथः सर्वगणं स्वस्ति। परावतं नासत्यानुदेथामुच्चाबुध्नं चक्रधर्जिह्मवारम्। षडन्नापो न पायनाय राजे सहस्राय दृश्यते गोतमस्य। विजृषो नासत्योतमव्यं रामञ्चलं राहिवीवच्यमानात्। राजीरतं जहितस्यादर्धस्यादित्पदीमकृणुतं कनीनाम्। तद्वान्नदासं स्यं चाभिष्टिमन्नासत्यावरोधम्। यद्विद्वांसा निधिविवापगोढमुत्तरसदा लोकसर्वन्दनाय। तद्वान्नरासनजेतं समुग्रमाविष्कृणोमि तन्निर्न वृष्टिम्। यद्यन्मयन्मध्वाधर्मणो वामस्वस्य शीर्ष्णा प्रयतीमुवाच। अजोहवीन्नासत्याकरावां महेयामन् पुरभुजा पुरन्धिः। सुदन्तच्छासूरिभवद्रिपत्या हिरण्यहस्तमस्विनावदत्तम्। आस्मावृकस्य वर्तीकामभीके युवं नरानासत्यामुक्तम्। उतो कविं पूर्भुजा युवं भगवानमकृतं विचक्षे। दरिद्रं दिवेरिवाक्षेदिवर्णमाजाखेलस्य परितज्ञायाम्। सद्यो जङ्घामायसीं विस्फलायैधने हिते सत्त्वे प्रत्यधत्तम्। शतं मेषां नृत्ये चक्षदानमृद्रास्वन्तं पितान्धञ्चकार। तस्मा अक्षीणा सत्या विचक्ष आधत्तं दस्राभृगजावनर्वन्। आवां रथं दुहिता सूर्यस्य कार्ष्णे वातिष्ठसर्वता जयन्ति। विश्वे देवा अन्वमन्यन्त हृद्भिः सत्यासतेथे। तदयातुं दिवो दासाय भक्तिर्भरद्वाजायाश्विनाहयन्ता। देवदुवाहसजनारथो वां वृषभश्च सिंहमानश्च युक्ता। सुक्षत्रं स्वमत्यमायस्वीर्यं नासत्यावहन्ता। आजह्नावीं समानसोमवाजे स्त्रीर्णो भागं दधातीमयातम्। परिविष्टं दाहुषं विश्वतस्यें सुरेभिर्नक्तमूढदोरजोभिः। बिन्दुना नासत्यारथेन विपर्वतां अजरयो आयातम्। एकस्यावस्त तोरावतं रणाय वसमस्विना सनये सहस्रा निगहतं चक्षुणा इन्द्रवन्ता वृषस्रवसो वृषणावरातीः सरस्वती चक्रस्यावदादानीचाचक्रपाददेवाः सजवे चिन्नासत्यासुधीभर्जसूरये स्पर्यं विद्यसुर्गाम् अवस्यते स्तोपते कृष्णिजाय ऋजूयते नासत्यासतीभिः वसन्नष्टमी दर्शनाय विष्णात्वं ददधुर्विश्वकाय दशरात्रिरसीवेनानभद्यो नवनद्धं स्मसितमुक्त्वा अन्तः विप्लुतं रेभमुदनिप्रवृत्तमुन्यन्यथः सोमामिव श्रुवेण प्रभान्तं सांसश्विनावोचमस्य पतिस्यां सुगमः सुवीराः उतपश्यन्न दीर्घमायुरस्तमिवेज्जरिमाणं जगम्याम् मध्वः सोमस्याश्विनामदाय प्रत्नो होतानिवासदेवा हरिष्मतीराजर्विश्रिता गिरिराजातं नासत्योपमाजैः यो वामश्विनामनसो रथस्वस्वोऽपि स आजिगाति येन गच्छतः सुकृतो दुरोणं तेन नरावर्तिरस्मभ्यं जातम् विभिन्नरामं भासः पाञ्चजन्यमृगीजातत्यं गणेन निनन्दादस्योरसीवस्य मायानुपूर्वं वेदना चोदयन्ता अस्वन्नगूढमस्विना दुरेवैर्नृषिन्नरावृषणारेभमुत्सु सन्तं व्रेणीभो विप्लुतं तं सोऽभिर्नवां जोर्यन्ति पूर्या कृतानि त्वां सन्ननिर्वेदेरुपस्थे सूर्यन्नदस्रातमशिक्षियन्तम् सुधे रुक्मन्नदर्शतं निखातमुदो मधुरस्तिना वन्दनाय तद्वान्नरासंस्यं वज्रेण कक्षीवतानासत्या परिज्मन् सपादस्वस्य वाजिनो जनाय सुतं कुम्भासिञ्चतं मधूना रास्तु पते कृष्णिजाय विष्णात्वं ददधुर्विश्वकाय घोषायै चित्तिदृढे दुरोणे पतिं योऽयं श्यावाजलसदीमदत्तं महाक्षोणस्यासिनाकन्वाय प्रवाच्यं तद्रेषणाकृतं वां यन्नार्हदाय श्रवो अद्यधत्तम् पुरोवर्पान्तस्विना दधानानि पेदवभूमधुरासुमस्त्वम् सहस्रसां वाजिनमप्रवीतमहिगणं तपस्यान्तरुत्नम् एतानि वां तपस्यासुदानो ब्रह्माङ्घोषं सुदानं रोदस्योः यद्वां पद्रासो अस्विनाहं ये यातपिशा च विदुषे च पाजम् नास्तिना गृणानावाजं विप्राय भुरनारदन्ता। सुता। अगस्त्ये ब्रह्मणा वावृधानासं विश्वनाम्ना सत्यार्णीतम् भजान्तासुक्षितिं काव्यस्य दिवो नपाता वृषणासयुक्ता हिरण्यस्येव कलसन्निखातमुदोपसप्तसमे अस्मिनाहन् युगं जलन्तं पुनर्युगानं चक्रसस्वतीभिः युगोरथं दुहिता सूर्यस्य सहस्रयाना सत्यावृणीत युगन्तुग्राय पूर्येभिरेवैः पुनर्मन्यावभवतं युवाना युगं भुज्यवर्णसो निःसमुद्राद्विभिरोभर्मित्रैरस्मैः अजो हवीरस्विनातौ व्यो वां प्रोढस्तमुद्रमव्यजगन्वान् निष्टमोहदस्युजारथेन मनो जवसा स्वस्ति अजो हवीरस्विनावर्तिकामास्नो यत्सीममुञ्जतं मृगस्य विजयुषाययतस्तान्वज्रे जातं विश्वाचो अहतं विषेण शरण्येषां नृत्ये मामहानन्तमप्रणीतमसीवेन पित्रा आक्षीरुद्रास्मे अश्विनावधत्तं ज्योतिरन्धाय चक्रधर्विचक्षे सुनमन्धाय भरमह्वयत्सा विकीरश्विना वृषणानरेति धारः कनीनाजिव चक्षदानरुद्रास्वः सतमेकं च मेषान् महीमाभूतिरस्ति नाम यो भूर्तस्रावं जिज्ञासं वृणीतः अथा युवामिदह्वयत्पुरन्धिरागच्छतं श्रीं वृषणावगोभिः अधेनुन्दस्रास्तर्या अम्बिषक्कामबिन्वतं शयवे अश्विनागा वंशजेभिर्विपदाय जायान्यो गतः पुरमित्रस्य योषाम् यकं मृगेणाश्विनावपन्तेषं ध्रुवन्तामनुषायदस्रा अभिदस्यं बपूरेणाधमन्तो ऋज्योतिश्चक्रसुरार्याय आसर्वणायास्विनादधीते स्वं शिरः प्रत्यैरयतम् सभां मधुप्रबोधधृतायन् बाष्टं यद्वस्रावपि कक्ष्यं वा सदा कवीसुपतिमा च देवान्यस्वाधियो अश्विना प्रावतं मे अस्मे रयन्ना सत्या बृहन्तमपत्यसाचं सत्यं राधा हिरण्यहस्तमस्ति नारलाना पुत्रं नाराभद्रिपत्या धत्तम् हस्त्यावामस्ति नाविकस्तमुज्जीवस ऐरयतं सुदानो एतानि वामस्विना वीर्याणि प्रभूर्यान्यायवो वोचन् ब्रह्म कृण्वन्तो वृषणायुवभ्यां सुवीरासो विदधमावदेव आवां रथो अश्विनाश्येन पत्ता सुप्रणीकस्त्ववाङ्यात्सर्वान् लोमत्यस्य मनसो जवीयान् त्रिबन्धुरो वृषणावातरम्भाः। त्रिबन्धुरेण त्रिवृता रथेन त्रिचक्रेण सुवृतायादमर्वाक्। इन्वतङ्गा इन्वतमर्वतो नो वर्धयतमस्तिना वीरमस्मे। प्रपद्यामना सुवृता रथेन दस्रामिमां शृणुतां श्लोकमद्रेः। किमङ्गवां प्रत्यवर्तिं गमिष्ठाहुर्विप्रासो अश्विनामुराजाः। आवां सेनासो अश्विना वहन्तु रथे युक्तास आसवः पतङ्गाः। ते अप्सुरो दिव्यासो न गृध्रा अभिप्रयो नासत्या वहन्ति। आवां रथं युवतिस्तिष्ठदत्र जुष्टीरारादुहिता सूर्यस्य। हरिवामस्मामपूषः पतङ्गामयो वहन्त्वर्षा अभीके। उद्वन्दनमैरसं दंसनाभिरुद्रे भन्दस्रावृषणासजीभिः। विष्टौव्यं पारयथः समुद्रात् पुनश्च वाणं चक्रधर्युवानम्। एव नीताय तप्तमूर्जमो मानमस्विनावधत्तम्। इमं कण्वायाभिरिक्ताय चक्षुः प्रत्यधत्तं चक्षुरिं ज्योतिषाणा। इमं धेनुं सजवेनाधितायापिन्वतमस्विना भूर्याय। गतं मर्तिकामं भसो निःप्रतिजङ्घां विस्फलायाधत्तम्। युवां श्वेतं वेदम इन्द्रजूतमहिजनमस्विना दत्तमस्त्वम्। यो होत्रवर्यो अभिभूतिमुग्रं सहस्रसां रणं दीर्घम्। तावान्नरास्तवसे सुजाता हवामहे अश्विना नाधमानाः। आनमुपवसुमतारथेन गिरो जुषाणासु पिताय यातम्। आस्येनस्य जवसानूतनेनास्ते यातं नासत्या सजोषाः। भवेहि मामश्विना रातहौ यस्रस्वत्समाया उषसोऽभ्योष्टौ। आवां रथं गुरुमायं मनोजुवं धीरास्त्वं यज्ञं जीवसे हुवे। सहस्रकेतुं बलिनं सहस्रं पृथ्वीवानं परिबोधामभिप्रयाः। ऊर्ध्वाधीति प्रत्यस्य प्रजामन्यथा इतस्मन् समायन्त आदिशाः। तदानि घर्मं प्रतीयन्योतय आवामूर्जानि रथमस्तिनारभते। त्रय्यन्मिथः पस्पृधानासो अग्मतशुभे मखा अमीतायाय घोरणे। युवोरः प्रवणे चेकिते रथो यदश्विना वहतः सूरिमावरम्। युवं भुज्युं भुरमाणं बिभिर्गतं स्वजक्तिभिर्विवहन्ता पितृभ्य आ। आदृष्टं भर्तर्वेषणा विजेन्या दासाय मही चेति वामवाः। युवोरश्विनावपूषे युवायुजं रथं वाणीयेव सुरस्य सध्यम्। आवां पतित्वं सख्याय जग्मुषीरोषा वृणीतजेन्या युवां पती। रुद्वं रेभं परिषूते रुरुक्षसो हिमेन घर्मं परितप्तमत्रये। युवं सयोगमसं नित्यदुर्गभिप्रदीर्घेण वन्दनस्तार्यायुषा। युवं वन्दनं निर्ऋतिं जनन्यजारसन्नदस्सागरनासमिन्वतः। क्षेत्रादा विप्रं जनसो विपन्यया प्रभामत्र विधते संसनाभुवत्। अगच्छतं कृपमाणं परावते पितस्त्वस्य त्यजसा निबाधितम्। सर्वतीरितभूतिर्योरहरित्राभीके अभवन्नभिष्टयः। तस्या वां मधुमन्मक्षीकारवन्मदे सोमस्यौषिजो वन्यति। युवन्दधीचो मन आविवासथो दाशिरः प्रतिभावश्यं वदत्। युवं पेतवे पुरुवारमश्विना स्पृधां श्वेतं तरुतारं दुवस्यथः। सर्यैरभिद्यं पृतनासु दुष्टरं चक्रत्यमिन्द्रमिव चर्षणीसहम्। आराधद्भोत्राश्विना वां को वां दोष उभयोः कथा विधात्यप्रचेताः। विद्वांसा विद्दुरः पृच्छेत विद्वानित्थापरो अचेताः। नो चिन्ममर्ते अक्रौ ता विद्वांसा हवामहे वां ता नो विद्वांसा मन्वावोचेतमद्य। प्रार्थ्यदयमानो युवाकुः विपृच्छामि भाग्या आनदेवान्यषट्कृतस्याद्भुतस्य दस्रा। भातं च सह्यसो इमं च लभ्यसो नः। तया घोषे भृगवानेन शोभे जया वाचा यजाति पज्र्यो वा। त्रैषयर्न विद्वान् सुरङ्गायत्वन्तकबालस्याहं सिद्धिविरेभास्विना वा। आक्षीषु भस्पतिदन् युवं यास्तं महोरं युवं पायं निरतसंसतम्। आनो वसो सुगोपास्यातं पातं नो वृतावघायोः। मा कस्मै घातमभ्यमित्रिणे मामा कुत्रा नो गृहेभ्यो धेनवो स्तनाभुजो अशिश्वीः। ीयं वित्रधीतये युवाकुराये च नो गीतं वाजवत्यै। विषे च नो विवीतं धेनुमत्यै। अश्विनारसनं प्रथमनस्त्वं वाजिनीवतोः। तेनाहं भूरि चाकन अयं समहमातनो ह्यादेजना अनु भवपेयं सुखोरथाः। स्वप्नस्य निर्भिरे भुञ्जतश्च देवताः। भारावश्रीणस्य तः तदिच्छारेण्यपात्रं देवयतां श्रवद्गिरो अङ्गिरसां दुरण्यन्। प्रयदानद्विष आहर्यस्यो रुद्रं स्वते अध्वरे यजत्रः। दीर्घद्यां सधरुणं गृहाय द्रुर्वाजाय द्रवीणं नरोगोः। अनुस्वदान्नाहितश्चक्षसव्रान्ये नामस्वस्य परिमातरङ्गोः। रक्षद्भवामरुणेः पूर्ण्यं रात्रो विशामङ्गीरसामनुद्योन्। रक्षद्वज्रं वियोतं तस्तं भद्यां चतुष्पदे नर्यायद्विपादे। अस्य मदे स्वर्यं दारुतायापीवृतमुस्रियानामनीतम्। प्रसर्गे त्रिगमं निवर्तत वज्रभो मानुनस्य दुरोमः। तुभ्यं वयो यत्पितरामनीतां राधस्तुरेतस्तुरणे भुरण्यो। सुयत्केरेज्ञायजन्तसभद्रुभायाः पयमुस्रियायाः। अथ प्रजज्ञे धरणिर्ममत्तु प्ररोचस्या उषसो न सूराः। इन्दुर्येभिराष्टस्वेदुहव्ये श्रुवेण सिञ्चन् चरणाभिधाव। सिद्ध्वा यद्वनधितिरपस्यात् सूनो अध्वरे परिरोधनागोः। यद्ध प्रभासिकृत्यान्वयद्यो न नर्विषे पस्पृशे दुराय। अष्टामहो दिव आदोहरीहर्जुम् नासाहमभियोधानमुत्तमम्। हरिव्यत्ते मन्दिरम् वृक्षन् हृदे घोरभसमद्रिभिर्वाताप्यम्। ममाय संरतिवर्तयो गोर्दिवो अस्मानमुपनीतमृद्ध्वा। उत्साहाय यत्र पुरोहोतमन्वान् परियासि पथैः। पुरायत्सोरस्तमसो अपीतेस्तमद्दिवः फलितं हेतिमस्य। कृष्णस्य चित्तलेखितं यतो दिवस्परिशुभ्रथितं तदादाः। अनत्वा महीपादसि अशक्रेभ्या वाक्षामा मदतामिन्द्रकर्मन्। त्वं वृत्रमाशयानं शिरासु महो वज्रेण शिष्वपो वराहुम्। त्वमिन्द्रणर्योजामोन्द्रेष्ठावातस्य सुविधावरिष्ठान्। पञ्चे काव्यभूषणा मन्दिनन्दार्यत्रहणं पार्यं प्रदक्षवज्रम्। त्वं सूरो हरितो रामजोन्द्रेन्धरश्चक्रमेत सोमाजनिन्द्र। दास्य पारं नामजिं नाव्यानामपि कर्तमवर्तयो यज्जून्। त्वं अस्यायिन्द्रदुर्हणायाः पाहि वज्रिवो दुरितादभीके। वाजान् रथ्यो अश्वबुद्ध्या निधेयन् विश्वपदे भूमृतायै। माते अस्मत्सु भजन्विदसद्वाजप्रमहस्तमिषो वरन्त। आनो भयमघवन्तो स्वर्यो मं ज्येष्ठास्ते सधमादस्याम। भद्रन्नो अभिवादयमनाः। हरिः पान्तं रघुवन्यवोऽन्धो यज्ञं रुद्राय विघृते भरध्वम्। दिवो अस्तोष्यसूरस्य वीरैर्विशुद्धेव मरुतो रोदस्योः। पत्नीव पूर्वहूतिं वा वृधध्या उषासानक्ता पुरुधा विदाने। कवीर्नाक्षं द्योतं वसाना सूर्यस्य श्रिया सुदृशीहिरण्यैः। अमर्तो नः परिज्ञावसर्गाममत्तु वातो अपां बृहन्वान्। शीतमिन्द्रापर्वता युवन्नस्तन्नो विश्वे वरिवस्यन्तु देवाः। तस्यामे यशसा श्वेतनाजीव्यन्तापान्तौ सुतो हुवध्यै। नमो नपातमपाङ्गृणध्वं प्रमातरास्मिनस्यायोः। आवोर्मन्यमोऽसुतो हुवध्यै घोरे वसन्तमर्जुनस्य नंसे। प्रवः पूर्णे रावणा अच्छावोचेयवसुधादिमग्नेः। श्रुतं मे मित्रावरुणाहमे मोदश्लोकं सदने विश्वदस्यै। श्रोतो न श्रोतो रादिः सुक्षेत्रा सिन्धुरद्भिः। सुवेदावां वरुणमित्ररातिर्गमां सदा वृक्षयामेषु भद्रे। श्रुतरथे प्रियरथे दधानाः सद्यः पुष्टिं मे रुन्धानादो अग्मन्। अस्य स्तोषे महिमगस्य राधस्तदासने मनोगुणस्मृतिराः। जनायः पद्रेभ्यो वाजिनी बाणस्वावतो रसिनो मह्यं भूमिः। जनायो मित्रावरुणावभिदृकपो नमां सुराध्यक्षयादृक्। स्वयं सयक्ष्मं हृदये निधत्त आपयतीं होत्राभिर्वृतावा। संराधतो नकुषो संसूदूतस्य ध्वस्तरो नरां भूत्रस्रवाः। निहृष्टरातिर्यातिबाढधृत्वा विश्वासुहृत्सुसरमिच्छूराः। अधर्मन्तानुहूषो हवं सूरे श्रोता राजानो अमृतस्य मन्त्राः। अभोजभोजन्नीरवस्य राधः प्रशस्तये महिनानुसमते। एतं सर्वं धामयस्य सूरेरित्यवोचन्दसदयस्य नंसे। निम्नानि येषु वसुतादीरारण्यस्वे धन्वन्तः प्रभृतेषु वाजम्। अन्नामहे दशदयस्य धासेर्यत्पञ्चबिभ्रतो यन्त्यन्ना। इष्टाष्टायष्टरस्य रेतयीशानाभस्तरोषयुञ्जते नृः। हिरण्यकर्णं मणिग्रीवमन्नस्तन्नो विश्वे परिपश्यन्तु देवाः। अर्यो गिरः सद्य आयज्ञुषीरोऽस्रास्रागन्तु भये चत्वारो मामसंसारस्य विश्वस्त्रयो राज्ञायवधस्य जिष्णोः। मित्रावरुणाधीर्भात्रा सूरो नाद्यौत्। रथो दक्षिणाया अयोध्यैनं देवासो अमृतासो अस्तु। कृष्णादृतस्थादर्या आलिहायास्तिगच्छन्ते मानुषायक्षयाय पूर्वा विश्वस्माद्भुवनादबोधिजयन्ते वाजं बृहते सनुत्री उच्चाव्यख्यद्युपतिः पुनर्भूरोषागन् प्रथमा पूर्वहूतौ तदद्यभागं विभजाधिवृध्यपुषो देवि मर्त्यत्रासु जाते देवो न अत्र सविता नामनागतो वोचति सूर्याय गृहमहनाजात्यच्छा दिवे दिवे अधिनामादधाना शिशासन्ति द्योतनासस्तदा घातग्रमग्रमिद्भजते वसूना भगस्य स्वसा वरुणस्य जामिरुषः सूनृते प्रथमाजरस्व अस्यासमध्यायो अघस्य धाता जये मतं दक्षिणया रथेन धीरतां सूनृतामुत्तरं धीरुधग्रयः सुजानासो अस्तु आर्घवसो नितपसावगूढाविष्कृण्वन्तुषसो विभातीः अवान्यतेत्यभ्यान्यतेति विषुरूपे अहनी सञ्चरेते परीक्षितोस्तमो अन्यागुहाकरद्यौ दुषासोऽसुजतारथेन सदृशीरद्य सदृशीर्जस्वो दीर्घं सदन्ते वरुणस्य धाम नमद्यास्त्रं सतं योजनान्येकैकान्तं परियन्ति सद्यः ज्ञानत्यन्नः प्रथमस्य नाम शुक्ला कृष्णादजनिष्टस्मृतीति श्रुतस्य जोषाणमीनाभिधामाहरहन्निष्कृतमाचरन्ति अन्येव तन्वा आससदानां देहि देवि देवमियक्षमाणम् संस्मयमानाय पतिः पुरस्तादाविर्वक्षां श्रीकृष्णे विभाति झङ्कासा मातृविष्टे भजोषाविस्तन्वं कृष्णे दृशेकम् भद्रात्तमोषो वितरं योच्छनदत्ते अन्या उषसो न सन्ता अस्मावतीर्गोमातीर्विश्ववाराजमानारश्मिभिः सूर्यस्य पराजयन्ति पुनराजयन्ति भद्रा नाम वहमाना उषासाः ऋतस्य रश्मिमानुयच्छमाना भद्रं भद्रं क्रतुमस्मासु धेहि नो अद्य सुभभाव्योच्छास्मासु राजो भगवत्सु तस्योः उच्छन्ते समिधाने अग्नाबुद्ध्यन् सूर्यमुर्गिया ज्योतिरश्वेत् देवो न अत्र सवितान्वर्थं प्रासावीद्धिपत्रचतुष्पदित्यै अमीनती देव्यानि व्रतानि प्रमिनती मानुष्या युगानि ईदृशीनामुपमासस्रतीनामायतीनां प्रथमोषाव्यद्यौत् एषा दिवो दुहिता प्रत्यदर्शज्योतिर्वसाना समना पुरस्तात्। ऋतस्य पन्थामन्वेति साधु प्रजानतीव दिशो मिनाति। उपो अदर्शि सुध्रुवो न वक्षो नोधायीवामिरकृतप्रियाणि। अद्मसन्न ससतो बोधयन्तीदस्वत्तमागात् पुनरेजुषीणाम्। पूर्वे अर्धे रजसो अप्यस्य गवाञ्जनित्यकृतप्रकेतम्। यो प्रसदे वितरं वरीयवो भावनन्ति पित्रोरुपस्था। एते देशा पूर्णमादिशेकं नादामिन्नपरिवृणक्ति जामिम्। रेपसा तन्वा आससदानानाद्भाजीषतेन महो विभाति। अभ्यादेव पुंसये प्रतीति गत्तानुजीवसनजेधनानाम्। याजेव पत्य उशति सुवासा पुराहस्तेव निरीणीते अप्साः। स्वस्वेध्यायस्यै योनिमारैरवैत्यस्याः प्रतिचक्ष्येव। गच्छन्तीरश्मिभिः सूर्यस्याञ्जन्ते समनगायि भौगाः। आसां पूर्वासामहसुश्रेणामपरा पूर्वा मध्ये पश्चात्। आत्मनवन्नव्यासीर्नो नमस्ते रेवगच्छन्तु सुदिना उषासाः। प्रबोधयोषः प्रणतो मघोऽन्यबुध्यमानाः पणयः सन्तु। रेवगच्छमघवद्भ्यो मघोनिरेव स्तोत्रे सोऽनृते जारयन्ति। अवेयमस्मैर्द्युपतिः पुरस्ताद्युङ्क्ते गवामरुणानामनीकम्। नवच्छादसदिप्रकेतुर्गृहं गृहमुपतिष्ठाते अग्निः। उत्ते वयश्चिद्वसतेरवक्तन्नरश्च चेति दुभाजो गोष्ठौ। अमासते वहति भूरि वाममुषो देवि दाजुषे मर्त्याय। स्तोम्या ब्रह्मणा मे वीवृधध्वमुसतीरुषासः। युष्माकं देवीरवसासनेम सहस्रिणं च सतिनं च वाजम्। रातारत्नं प्रातरित्वा दधाति तन्ति कित्वादिगृह्यानि धत्ते। तेन प्रजां बद्धयमानायूराजस्तोषेण सचते सुवीराः। सुपुरसस्सु हिरण्यस्वस्वो बृहदस्मैव यगिन्द्रो दधाति। यस्वायन्तं वसूना प्राचरित्वो मुक्षीजयेव पतिमुत्सिनाति। आयमद्य सुकृतं प्रातरिच्छन् निष्ठेः पुत्रं वसुमता रथेन। हंसोः सुतं पाययमत्सरस्य क्षयद्वीरं वर्धय सूनृताभिः। उपक्षरन्ति सिन्धवोपयो भुवगीधानं च यक्ष्यमाणं च धेनवाः। अनन्तं च वपुरिं च श्रवस्य वो घृतस्य धारा उपयन्ति विश्वताः। नाकस्य पृष्ठे अधितिष्ठति श्रुतो यः प्रणादि सह देवेषु गच्छति। तस्मा आपो घृतवर्षन्ति सिन्धवस्तस्मा इयं दक्षिणा पिन्वते सदा। दक्षिणावतामिदिमानि चित्रा दक्षिणावतां दिवि सूर्यासः। दक्षिणावन्तो अमृतं भजन्ते दक्षिणावन्तः प्रतिरन्त आयुः। पृणन्तो दुरितमेन आरन्नादारिणः सूरयः संहतासाः। अन्यस्तेषां परिधिरस्तुतस्थितप्रेणन्तमभिसंयन्तु शोकाः। स्तोमान् प्रभरे मनीषा सिन्धावधिक्षियतो भाग्यस्य। यो मे सहस्रममीमीत समानतोऽर्तो राजा स्रव इच्छमानः। शतं राज्ञो नाधमानस्य निष्कान् शतमस्मान् प्रयतान् सद्य आदम्। शतं कक्षीवा असुरस्य गोनां दिविश्रवो जनमाददान। उपमास्यावास्वनयेन दत्ता मधुमन्तो दशरथासो अस्तु। षष्टिसहस्रमनुगव्यमाघात्समर्थक्षीवान्नभिवृत्ते अह्नाम्। चत्वारिंशद्दशरथस्य सोणां सहस्रस्याग्रे श्रेणिं नयन्ति। कुशनावतो अत्यान् कक्षीवन्त उदमृक्षन्त भद्राः। पूर्वावनप्रयाति मादादेवस्त्रीयुक्ता अष्टापरिधाय शोकाः। सुबन्धभोजे विश्याय भौग्ना अनस्वन्तस्त्वमैरन्त भद्राः। आराधिता परिलधिता याकाशीके भजङ्गहे। दिवह्यं भोज्या सदा। उपोपमे परावृषमामे दभ्राणि मन्यथाः। सर्वाहमस्मि लोभसा गन्धारीणामिवाभिका। अग्निं होतारं मन्ये दास्वन्तं वसुं सूनुं सहसो जातवेदसं विप्रन्न जातवेदसम्। ऊर्ध्वयास्मद्भरो देवो देवास्या कृपा। हृदस्य विभ्राष्टिमनोमष्टिशोचिषा जिह्वानस्य सर्पिषाः। यजिष्ठन्त्वा यजमानाहुरेण ज्येष्ठमङ्गीरसां विप्रमन्नाभिर्विप्रेभिः सुप्रमन्नाभिः। परिज्ञानमिभद्यां होतारं दर्शनीनाम्। शोचिष्के संवृणं यमिमामि सप्तावन्तु दूतजे विशाः। स हि पुरोजसा विरुक्मदादीद्यानो भवति गृहन्तरः परसन्नद्रोहन्तरः। यस्य समृतौ श्रुवध्वने वयस्थिरम्। विश्रहमानो यमते नाजते संभासरानायते। नादीतस्मानुदुर्यथा विजेते जिष्टाभिरनिर्धास्यवसे दास्यवसे। पुरो निगाहते तक्षद्वनेव सोतिषा। स्थिरं। चिदन्ना निरीनात्योजसा निस्थिराणि चिदोजसा। तमस्य वृक्षमुपरासु धीमहि नक्तं यः दिवादरादप्रायुषे दिवादरात्। आदस्यायुर्प्रभणवद्वीरुषर्मनसूनवे भक्तमभक्तमभोग्यन्तो अजराः अग्नयोग्यन्तो अजराः। महिषद्भो न मारुतं स्विष्टनिरप्नस्पतिषून्वरास्विष्टनिरार्तनास्विष्टनीः। आदध्वन्यान्यादुर्यज्ञस्य केतुबर्हणा अधस्मास्य हर्षतो हृषीवतो विश्वे जुषन्त पन्थान्नरः शुभेन पन्थाम्। विराजतीस्तासो अभिद्यवो नमस्यन्त उपवोचन्त भृगवो मध्वन्तो दासा भृगवः। अग्निरेशे वसूनां सुतिर्यो धर्मिरेषाम्। व्याधिधीर्वानिषेष्टमेधीरावनिषेष्टमेधीरः। विश्वासां त्वाभिषां पतिं भवामहे सर्वासां समानन्दं पतिं भुजे सत्यगर्वाहसं भुजे। अजेषन्मानुषाणां पितुर्नयस्यासया अमीच विश्वे अमृता सावयो हव्या देवेष्वावयाः। त्वमग्ने सहसा सहं सृष्टिन्दमो जायसे देवतातये ऋजन्म देवतातये। सृष्टिन्दमोहिते मतो द्युम्निन्दमभुतक्रतोः। अधस्माते परिचरन्त्यजरसृष्टिमानो नादर। नमो महे सहसा सहस्वदमुषर्बुधे वसुतेनाग्नये स्तोमो बभूत्वग्नये। प्रतियदीन्द्रविष्णान् विश्वासुक्षासु जोगुमे। अग्रे रेभो न जरदर्षूणां ज्योतिर्होतर्षूणाम्। तनो नेदिष्ठं ददृशानाभराग्ने देवेभिः सजनासेतुना महोरायः सुचेतुना। महेशविष्ठनस्पृधि सञ्चक्षे भुजे अस्यै। महेस्तोतृभ्याः मघवन् सुरेभ्यं वसीरुग्रो न समसा। अजयञ्जायतमनोधरेव निहोताय ज्येष्ठमुद्जामनुव्रतमग्निस्वमनुव्रतम्। विश्वसृष्टिः सखीयते रजिरेव स्रवस्यते। अदब्धोः दानिषादजिलस्पते बलीवेदगिलस्पते। संयज्ञसाधमपि वादयामः श्रुतस्य पथा नमसो हविष्मता देवता हविष्मता। सनभूर्जामुपावृत्त्यया कृपाणजोर्यति। यम्मातरिष्टामनवे परावतो देवं भाः परावताः। देवेन सद्यः पर्येति पार्थिवं मुहुर्गीरेतो वृषभः कणिक्रदद्धद्रेदः कणिक्रदद्। शतं चक्षाणो अक्षभिर्देवो वनेषु दुर्वणीः। ततो दधानमुपरेषु सानुष्वग्निः परेषु सानुषु। स पुरोहितो दमे दमेऽग्निर्यज्ञस्याध्वरस्य चेतति कृत्वा यज्ञस्य चेतति। तत्त्वा मेधायेषु यते विश्वा जातानि पस्पशे। यतो घृतश्रीनदीधिरजायत वह्निर्मेधा अजायत। तत्त्वायतस्य तमेषेषु पृञ्चतेऽग्नेरवेण मरुतान्न भोज्येषिराय न भोज्या। तस्मादानमिन्वादिवसूनां च मज्मना। सहस्रासते दुरितादभिष्कृतः संसादघातभिष्कृताः। विश्वो विहाय अरतिर्वसर्दधे हस्ते दक्षिणे धरण्यर्नशिस्रसस्रभस्य यानशिस्रसत्। विश्वस्मायिते रुध्यते देवत्रा हव्यमोहीषे। विश्वस्मायत्सुकृते बालमृण्वत्यग्निर्द्वारा गृण्वति। समानोषे वृजने सन्तमोहितो यज्ञेषु न विस्पतिः प्रियो यज्ञेषु विस्पतिः। हव्यामानुषाणामिलाकृतानि पत्यते। सहस्रासते वरुणस्य धूर्तेर्महो देवस्य धूर्तेः। अग्निं होतारमेण देवसूधितिं प्रियं चेतिष्ठमरजन्ये रिरे हव्यवाहन्ये रिरे। विश्वायुं विश्ववेदसं होतारं यजतं खनिम्। देवासो रण्डमवदेव सूयवो गीर्भिरण्डं वसूयाः। అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే. శ్రీ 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 లలితా త్రిపుర సుందరి పీఠం సింహాచలం.